मणिकर्णिके हरिहरौ सायुज्य मुक्तिप्रदौ पारन्तौ गुरुतः परस्परमुभौ चन्द्रो प्रयाणोत्सवे मद्रूपो मनुजोऽयमस्तु हरिणा प्रोक्तः शिवस्तत्क्षणात् तन्मध्याभृगुलाञ्जनो गरुडगः पीताम्बरो निर्गतः इन्द्राद्याश्रिदशाः पतन्ति नियतम् भोगक्षये ये पुनः जायन्ते मनुजास्ततोऽपि पशवः कीटाः पतङ्गादयः ये मातर्मणिकर्णिके तव जले मज्जन्ति निष्कल्मषाः सायुज्येऽपि किरीटकौस्तुभधर नारायणास्युर्नराः काशीधन्यतमा विमुक्तिनगरी सालङ्कृता गङ्गया तत्रेयं मणिकर्णिका सुखकरी मुक्तिर्हित किङ्करी स्वर्लोकस्तुलितः सहैव विबुधैः काश्या समं ब्रह्मणा काशीक्षोणितले स्थिता गुरुतरा स्वर्गो लघुत्वं गतः गङ्गातीरमनुत्तमं हि सकलं तत्रापि काश्युत्तमा तस्यां सा मणिकर्णिकोत्तमतमा यत्रेश्वरो मुक्तिदः देवानामपि दुर्लभं स्थलमिदं पापौघनाशक्षमम् पूर्वोपार्जित पुण्यपुण्यगमकम् पुण्यैर्जनैः प्राप्यते दुःखाम्भोधिगतो हि जन्तु निवहस्तेषां कथं निष्कृतिः ज्ञात्वा तद्धि विरिञ्चना विरचिता नारायणसी शर्मदा लोका स्वर्गमुखास्ततोऽपि लघवो भोगान्तपादप्रदाः काशी मुक्तिपुरी सदा शिवकरी धर्मार्थमोक्षप्रदा एको वेणुधरो धराधर श्रीवत्सभूषाधरः योऽप्येकः किल शङ्करो विषधरो गङ्गाधरो माधवः ये मातर्मणिकर्णिके तव जले मज्जन्ति ते मानवाः रुद्रावाहरयो भवन्ति बहवस्तेषां बहुत्वं कथम् त्वत्तीरे मरणं तु मङ्गलकरम् देवैरपि श्लाघ्यते शक्रस्तं मनुजं सहस्रनयनैर्द्रष्टुं सदा तत्परः आयान्तं सविता सहस्रकिरणैः प्रत्युद्गतो भूत् सदा पुण्योऽसौ वृषभोऽथवा गरुडगः किं मन्दिरं यास्यति मध्याह्ने मणिकर्णिका स्नपनजम् पुण्यं न वक्तुं क्षमः स्वीयैरब्धशतैश्चतुर्मुखधरो वेदार्थदीक्षा गुरुः योगाभ्यासबलेन चन्द्रशिखरस्तत्पुण्यपारङ्गतः त्वत्तीरे प्रकरोति सुप्तपुरुषम् नारायणं वा शिवम् कृच्छैः कोटिशतैः स्वपापनिधनम् यच्चाश्वमेधैः फलम्
तत्सर्वं मणिकर्णिका स्नपनजे पुण्ये प्रविष्टं भवेत् स्नात्वा स्तोत्रमिदं नरः पठति चेत् संसारबाधो निधिम् तीर्त्वा पल्वलवत् प्रयाति सदनं तेजोमयं ब्रह्मणः